श्री दुर्गा सप्तशती षष्ठोऽध्यायः धूम्रलोचनवध। ध्यानम्। ॐ नागदीश्वरविष्टरां फणिफणोत्तस्सोरुरत्नावली बाष्पद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां पराम् सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतोमर्षपूरित समाचष्ट समागम्य दैत्यराजाय विस्तरा। तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टत सक्रोधप्राह दैत्यानाम् अधिपं धूम्रलोचनम्। हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारित तामानय बलाद्दुष्टां केशाकर्षणविह्वलां तत्परित्राणद कश्चिद् यदि वोत्तिष्ठते पर स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचन वृतषष्ट्या सहस्राणाम् असुराणां द्रुतं ययौ। स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चै प्रयाहीति मूलं शुम्भनिशुम्भयो। न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयां यद्य केशाकर्षणविह्वलाम्। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृत बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तसोऽभ्यधावत्ताम् असुरो धूम्रलोचन हुङ्कारेणैव तं भस्म सा चकाराम्बिका तत। अतः क्रुद्धं महासैन्यम् असुराणां तथाम्बिकाम् ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधै ततो धृतसटकोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या स्ववाहन कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्याचादरेणान्यान् स जगान महासुरान् केषांश्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरस कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां दुतकेसर क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना। श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा तत चुकोपदैत्याधिपति शुम्भप्रस्फुरितादर आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि व संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये षष्ठोऽध्यायः।